श्री विष्णु सहस्रनामं पूर्वपीठिका 10, 11 and 12 सन्धि। श्री भीष्म उवाच जगत्प्रभुं देवदेवं जगत्प्रभुं देवदेवं जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं अनन्तं पुरुषोत्तमं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः पुरुषः सततोत्थितः पुरुषः सततोत्थितः जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं तमेव चार्चयन्नित्यं तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च ध्यायन् स्तुवन् नमस्यंश्च ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च यजमानस्तमेव च यजमानस्तमेव च तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुम् अनादिनिधनं विष्णुम् अनादिनिधनं विष्णुम् सर्वलोकमहेश्वरं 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 लोकाध्यक्षं स्तुवन्नित्यं लोकाध्यक्षं स्तुवन्नित्यं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत् सर्वदुःखातिगो भवेत् सर्वदुःखातिगो भवेत् अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। श्री भीष्म उवाच जगत्प्रभुं देवदेवं अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च अनादिनिधनं विष्णुम् सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्।